Shri Gurubhyo Namaha Harihi Om Shri Narayana Pandita Krita Shri Shiva Stuti स्फुटं स्फटिक सप्रभं स्फुटितहाटक श्रीजटं शशाङ्कदलशेखरं कपिलफुल्लनेत्रत्रयं तरक्षुभरकृत्तिमद्भुजगभूषणं भूतिमत् कदानुषितिकण्ठते वपुरपेक्षते वीक्षणम् त्रिलोचन विलोचने लसतिते ललामायिते स्मरो नियमघस्मरो नियमिनाम भोद्भस्मसात् स्वभक्तिलतया वशीकृतपती सतीयं सती स्वभक्तवशगो भवानपि वशी प्रसीद प्रभो महेश महितोऽसि तत्पुरुष पूरुषाग्र्यो भवान् अगोर रिपुगोर ते नवम वाम देवाञ्जलिः नमः सपदि जात ते त्वम् इति पञ्चरूपोञ्चिथ प्रपञ्चय च पञ्चवृन् मम मनस्तमस्ताडय रसा घन रसा नला निलवियत् विवस्वद्विधु प्रयष्टृषु निविष्टमित्यज भजामि मूर्त्यष्टकम् प्रशान्तमुत भीषणं भुवनमोहनं चेत्यहो वपुंषि गुणपुंषि देहमहमात्मनोऽहं विदे विमुक्ति परमात्मनां तव षडत्वनामास्पदम् पदं निगमवेदिनो जगति वामदेवादयः कथञ्चित् उपशिक्षिता भगवतैव संविद्रथे वयं तु विरलान्तरा कथमुमेष तन्मन्महे कठोरितकुठारया ललितशूलया वाहया रणड्डमरया स्फुरद्दरिणया सकट्पाङ्गया चलाभिरच्चलाभिरप्यघनिताभिर्मुन्नृत्यथ चतुर्दश जगन्ति ते जय जयेत्ययुर्विस्मयम् पुरुत्रिपुररन्दनं विविधदैत्यविध्वंसनम् पराक्रमपरम्परा अपि परा न ते विस्मयः अमर्षबलहर्षितक्षुभितवृत्तनेत्रोज्ज्वलज् ज्वलज्ज्वलन्न हि लयाशलभितं हि लोकत्रयम् सहस्रनयनो गुहः सहसहस्ररश्मिर्विदुः बृहस्पतिरुतापतिः ससुरसिद्धविद्यादराः भवत्पदपरायणा श्रियमिमां ययुप्रार्थिनां भवान् सुरतरुदृशं दिश शिवां शिवावल्लभ तव प्रियतमात् अतिप्रियतमं सदैवान्तरं पयस्युपहितं कृतं स्वयमिव श्रियो वल्लभम् विविद्य लघुबुद्धय स्वपरपक्षलक्षायितम् पटन्ति हि लुटन्ति ते शठहृदः शुचा शुण्डिताः विलासनिलयश्चिता तव शिरस्ततिर्मालिका कपालमपि ते करे त्वमशिवस्यनन्तर्धियाम् तथापि भवतः पदं शिव शिवेत्यदो जल्पताम् अकिञ्चन न किञ्चन वृजिनमस्ति भस्मीभवत् त्वमेव किल कामधुक् सकलकाममापूरयन् अपि त्रिनयन सदा वहसि चात्रिनेत्रोद्भवम्
विषम विषदरान् दधत् पिबसितेन चानन्दवान् निरुद्धचरितोचिता जगदधीशते भिक्षुता नमः शिव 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 शिवार्तक्रुन्ता शिवम् नमो हर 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 हरान्तरीं मे दृशम् नमो भव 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 प्रभव भूतये सम्पदाम् नमो मृड नमो नम नम उमेश तुभ्यं नमः सतां श्रवण पद्धतिं सरतु सन्नतोक्तेत्यसौ शिवस्य करुणान्कुरात् प्रतिकृतात् सदा सोदिता इति प्रतितमानसो व्यतितनाम नारायणः शिवस्तुतिमिमां शिवां लिकुचसूरिसूनुःसुतीः इति लिकुचसूरिसूनु नारायणपण्डिताचार्य विरचितं श्रीशिवस्तुति सम्पूर्णम् हरिः ॐ तत्सत्